ओ भैरवो भूतनाथश्च भूतात्मा भूतभावनो क्षेत्रज्ञं क्षेत्रपालश्च क्षेत्रगत क्षत्रियो विराट् श्मशानवासी मासाशी खपराशी स्मरान्तकम् रक्तपः पानपः सिद्धः सिद्धिगः सिद्धिसेवकः कंकालकालश्यमन् कलाकाष्ठातनुकविः त्रिनेत्री बहुनेत्रश्च तफापिङ्गललोचनम् शूलपाणि खड्गपाणि कंकाली धूमलोचनः अणभीरुभैरवीनाथो भूतपो योगिनीपतिः खण्डाघनहारी च धनवान् गतिमानवान् नागहारो नागपाशो व्योमकेशपालभृत् कपालमाले च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्तिशिखा च त्रिलोक्यपाः त्रिनेत्रतनयो डिम्भ शान्त शान्तजनप्रियः बटुपो बहुवेशश्च खट्वाङ्गवरभारतः भूताध्यक्ष अशुभकिंहिंसुकापरिचारकः भूतो दिगम्बरः शूरो हयः पाण्डुरो च शान्ति सिद्ध शङ्करः प्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्त शिखी सख भूधरो भूधराधीशो भूपतिर्भूधरात्मगः कंकालधारी मुंडो च नागयज्ञोपवीतिक जघड़ो मोहनः स्तंभो मारण शोभणस्तथा शुद्धो नीलाजलं दैत्यो दैत्यः मुण्डभूषितः बलिभुग्बलिधं दैत्यवीर नाझी पराक्रमः सर्वापकारा
नामाष्टशतमुत्तमम्